ओम श्री परमात्मने नमः। गीताभ्यासे 11.47 मया प्रसन्नेन तवार्जुनेदं। श्रीभगवान् उवाच पदच्छेदैः श्रीभगवान् उवाच मया प्रसन्नेन तवार्जुनेदं पदच्छेदैः मया प्रसन्नेन तव अर्जुन इदं रूपं परं दर्शितमात्मयोगात् रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्वमनन्तमाद्यं तेजोमयं विश्वम् अनन्तम् आद्यं यन्मे त्वदन्येन न दृष्टपूर्वं यत् मे त्वदन्येन न दृष्टपूर्वं वाक्यांशशः विश्लेषणम् I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः श्रीभगवान् उवाच अर्जुन मया प्रसन्नेन इदं तेजोमयं विश्वम् अनन्तम् आद्यं परं मे रूपं तव आत्मयोगात् दर्शितम्. The word tava in 2a has proximity and hence association with maya prasannena. It must not be associated with rupam. Tava rupam instead of me rupam would be a havoc. Actually, tava, which is shashti, has to be taken to be chaturtharthi shashti. So, tava darshitam to be taken as te darshitam, where te in chaturthi is vyaktivachikam karmapadam of darshitam. Alternatively, one can take tava to be connected with Atma Yoga, making tava Atma Yoga as a phrase. Yat tvadanyena na društapurvam. The word društapurvam is a compound word with compounding of društam and purvam. The component društam merits to be put as a krudantam. The karmi prayogaha inherent in društam is endorsed by tritiya of tvadanyena. अन्वेषः शब्दाभ्यासः श्रीभगवान् उवाच श्रीभगवान् श्रीभगवत् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं श्रीमाञ्च असौ भगवाञ्च इति श्रीभगवान् मध्यमपदलोपि द्वन्द्वः श्रीमान् दि मध्यमपदम् इस् मान् श्रीमान् श्रीमत् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं श्री प्लस मत् श्री ग्लोरी स्त्रीलिङ्गं भगवान् भगवत् विशेषणम् अत्र पुल्लिङ्गं प्रथमा एकवचनं भग प्लस वत् भगः रेडियन्स् हेलो उवाच वच् धातोः लिटि प्रथमपुरुषः एकवचनं वच् वचन् परिभाषणे टू स्पीक टू टेल टू टॉक अदादिः द्वितीयगणीयः परस्मैपदी द्विकर्मकः अनिट् अर्जुन पुल्लिङ्गं सम्बोधनम् एकवचनं मया प्रसन्नेन तव इदं तेजोमयं विश्वम् अनन्तम् आद्यं परं मे रूपम् आत्मयोगात् दर्शितं मया अस्मत् सर्वनाम तृतीया एकवचनं प्रसन्नेन प्रसद् धातोः क्तविशेषणं प्रसन्न अत्र पुल्लिङ्गं तृतीया एकवचनं प्रसन्न पास्ट पार्टिसिपल प्योर क्लियर ब्राइट limpid, elucid, transparent. प्रसन्न दिक्पांशु विविक्तवातम कूलंकशेव सिंधु प्रसन्न अंभस तटतरुज्य. Yes, pleased, delighted, propitiated, soothed. Same verse has been quoted. Maya prasannena tavarjunedam रूपम परम दर्शितमात्म योगा. तव युष्मत् सर्वनाम षष्ठी एकवचनम् इदं सर्वनाम अत्र नपुंसकलिङ्गं प्रथमा एकवचनं तेजोमयं तेजोमय विशेषणम् अत्र नपुंसकलिङ्गं प्रथमा एकवचनं तेजोमय ग्लोरियस ब्राइट ब्रिलियंट लुमिनस तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम्. Same verse has been quoted. Bhagavad Gita 11.47. Full of energy, spirited. This is better. Bright, brilliant, luminous.
विश्वं सार्वनामिकं विशेषणम् अत्र नपुंसकलिंगं प्रथमा एकवचनं विश्व प्रोनोमिनल एडजेक्टिव विश्व उणादि ऑल होल एंटायर यूनिवर्सल स सर्वनामा स च विश्वरूपः दिस इज फ्रॉम भागवतम 6-4-28 everyone all pervading omnipresent this is the good meaning अनंतम अनंत एंडलेस लिमिटलेस विशेषणम अत्र नपुंसकलिंगम प्रथमा एकवचनम न अंतः यस्य तत् न बहुव्रीहि सो एंडलेस लिमिटलेस आद्यम आद्य विशेषणम अत्र नपुंसकलिंगम प्रथमा एकवचनम आद्य एडजेक्टिव आदौ भवः यत् फर्स्ट प्रिमिटिव बीइंग एट द बिगिनिंग बीइंग एट द हेड एक्सेलेंट unparalleled preeminent foremost yogi param sthan upaiti chadyam this is from Bhagavad Gita 8-28 actually same reference also has been quoted 1131 also has been quoted 1147 has been quoted 15:4 has been quoted this is as good as a word index from Bhagavad Gita for the word adyam param par supreme विशेषणम अत्र नपुंसकलिंगम प्रथमा एकवचनम मे अस्मत् सर्वनाम अत्र षष्ठी एकवचनम रूपम रूप फॉर्म काउंटेनेंस नपुंसकलिंगम प्रथमा एकवचनम आत्मयोगात् आत्मयोग पुल्लिंगम पंचमी एकवचनम आत्मना योगः अथवा आत्मना सह योगः अथवा आत्मनः योगः आत्मन पुल्लिंगम सेल्फ सोल योगः इंटरट्वाइनिंग दर्शितम दृश धातोः निचः क्त विशेषणं दर्शित शोन अत्र नपुंसकलिंगम प्रथमा एकवचनं यत् त्वदन्येन दृष्टपूर्वं न यत् सर्वनाम अत्र नपुंसकलिंगम प्रथमा एकवचनं त्वदन्येन त्वदन्यत् सार्वनामिकं विशेषणम् अत्र पुल्लिंगम तृतीया एकवचनं त्वत्तः अन्यः त्वदन्यः पंचमी तत्पुरुषः दृष्टपूर्वं दृष्टपूर्व विशेषणम् अत्र नपुंसकलिंगम प्रथमा एकवचनं पूर्वं दृष्टम् इति दृष्टपूर्वं सीन अर्लियर न नो नॉट अव्ययम् अन्वयार्थः ओवरऑल मीनिंग श्री भगवान उवाच सेड अर्जुन ओ अर्जुन मया प्रसन्नेन तव इदं तेजोमयं विश्वम् अनंतम आद्यम परम मे रूपम आत्मयोगात् दर्शितम बीइंग प्लीज्ड मया प्रसन्नेन I have shown you by intertwining of souls atma-yoga this supreme form of mine supreme param roopam of mine me roopam full of splendor tejomayam universal vishwam anantam unending and adyam primal yat twadanyena drishtapurvam na which has been never seen before by anybody other than yourself छंदो विश्लेषण मया प्रसन्नेन तवार्जुनेदम एकादश अक्षराणि मया प्र एका द्वे एका सन्नेन द्वे द्वे एका तवार्जु एका द्वे एका नेदम द्वे द्वे मात्राः एका द्वे एका जभान ताराज जभान जत ज गग गणैः उपेन्द्रवज्रावृत्तम् रूपम परम दर्शितमात्मयोगात् एकादश अक्षराणि रूपम प द्वे द्वे एका रम दर्शि द्वे द्वे एका तमात्म एका द्वे एका योगात् द्वे द्वे मात्राः सो ताराज ताराज जभान तत ज गग गणैः इंद्रवज्रावृत्तम् तेजोमयं तेजोमयं विश्वमनन्तमाद्यम् एकादश अक्षराणि तेजोम द्वे द्वे एका यम विश्व द्वे द्वे एका मनंत एका द्वे एका माद्यम द्वे द्वे मात्राः सो द्वे द्वे एका ताराज ताराज जभान तत ज गग गणैः इंद्रवज्रा वृत्तम् यन्मे त्वदन्ये ननदृष्टपूर्वम् एकादश अक्षराणि यन्मे त्व सो द्वे द्वे एका
दन्येन द्वे द्वे एका न दृष्ट न दृष्ट ओके एका द्वे एका and पूर्वम द्वे द्वे मात्राः. So ताराज जभान तज ग गणैः इंद्रवज्रा वृत्तम. First line is Upendra Vajra. Because of that, अस्मिन् एकादशाध्याये सप्तचत्वारिंशत्तमे श्लोके उपजाति छन्दः. स्वाध्यायः. Notes of self-study. The word Atman has two meanings: self, soul. In turn, the word Atma Yoga can be deciphered so much variously that a singular translation cannot bring forth all the meanings. Grammatically, Nadruštapurvam is the same as Adruštapurvam in 11-45. But one can agree that in this Vakyansha, Yat me Purvam Todanye Nanadruštapurvam, Todanyena Nadruštapurvam, it has to be Nadruštapurvam. It cannot be replaced by Adruštapurvam. Try to parse the phrase variously. Not possible. So, Nadruštapurvam, absolutely perfect. By saying Twadanyena na Društapurvam, Shri Krishna is underlining that Arjuna is exceptional. All the saints and sages were saints and sages because they have been exceptional in his perception. What all of us should also strive for is to be exceptional in his perception. Right? Shubhamastu.